నమస్కారం నా పేరు సరయు పార్సీ నేను ఫోర్త్ గ్రేడ్లో చదువుతున్నాను మేమిప్పుడు హూస్టన్ టెక్సాస్లో ఉంటున్నాం ప్రార్థన వసు వసు కంచురం తీవీ పరమానందం కృష్ణోవందే జగద్గురు వందే जगद्गुरुम् ॐ श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ पञ्चदशोऽध्यायः श्रीभगवानुवाच श्लोकम् ऊत्वमूलमदशाखम् अश्वत् हुरव्ययं चन्दांसि यस्य पर्णानि यस्तु वेदसवेदवेत् रडवश्लोकम् आदयश्चो त्वं प्रसृतास्तस्य शाखा कुन विषयप्रवालाः అదశ్చూ్యనుసంతని కమానుబంధీని మనుష్యలొకే మూడోశ్లోకం నూపమశేహకథోపలప్యే నాతో నేర్న సంప్రతిష్ట అశ్వమేనం సువిరుఢమూలం అసంగశస్ దృఢేన చి नालकौ श्लोकं ततः पदं तत्परिमार्गितव्यै यस्मिन् गतानानिवतन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यत्तः प्रवृत्तिः प्रसुता पुराणी ऐदव श्लोकम् निर्माणमोहाजितसङ्गदोषा अत्यात्मनित्या विनिवृत् कामाः द्वन्द्वैर्विमुक्ता सुखदुःखसङ्गै क्षण्यमूढात् पदमव्ययन्तत् आरवश्लोकं न तत्पासयति सूर्यो न शशाङ्को न पावकः यत्का त्वन निवर्तन्ते तत्ताम परमं मम एडवश्लोकम् ममैवांशो जीवलोके जीवभूतः सनातनः मनश्शष्टनिन्द्रियाणि प्रकृतिस्थानि कर्षति एदौ श्लोकं शरीरै यच्चाप्युत्क्रामतीश्वरः गृही त्वैतानि संयाति वायुर्गन्धानि वाशयात् तमिदवश्लोकं श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायो विषयानुपसेवते पदवश्लोकं

यतन्तो योगिनश्चैनं यतन्तो यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः श्लोकम् यदादित्यगतं तेजो क्जगद्भासयतिखिलं यच्छन्द्रमसि यच्चाग्नो तत्तेजो विद्धि मामकं पदमूलश्लोकं कामाविश्य च भूतानि धारयाम्याहमोजसा पुष्णामि चौषधीस्सर्वस् सोमो भूत्वा सोमो भूत्वा रसात्मक पदनालवा श्लोक अहो वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्यं चतुर्विधम् <स्त्रीणा> पदिहेनो श्लोकम् सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं पदहारो श्लोकम् पुरुषौ लोके क्षरश्चा क्षर एव च क्षरः सर्वाणि भूतानि कूटस्थो क्षर उच्यते श्लोकम्, उत्तमः पुरुषस्त्वन्यः परमात्मे जुदा हृता यो लोकत्रयमाविश्य विभर्तव्यय ईश्वर पद्दव श्लोक यस्मात्क्षरमतीतो हम अक्षरादपि चोत्तमः अतोस्मि लोके वेदे च पुरुषोत्तमः पंतमिदो श्लोकम् यो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद्भजति मां सर्वभावेन भारत श्लोकम् इति गुह्यतमं शास्त्रम् इदमुक्तं मया सघ मया नघ एतद्बुद्ध्वा एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत पुष्पिका ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णात् శ్రీకృష్ణార్జున సంవాదేరుషోత్తమయోగో నామశ్యాయ శ్రీకృష్ణాపణమస్తు ప్రాథనా योगेशं सच्चिदानन्दो वासुदेवो व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णो वन्दे जगत्कुरु श्रीकृष्णो वन्दे जगत्गुरु नमस्कारम्